नमस्कारः। अद्य वयं न्यायावयवाः इति विषये पश्यामः। न्यायो नाम अनुमानम् इति पूर्वमुक्तम्। नीयते लोकव्यवहारः अनेन इति व्युत्पत्त्या न्यायशब्देन अनुमानम् उच्यते इति अस्माभिः पूर्वमुक्तम्। इदानीं न्यायावयवाः इति विषये किञ्चित् उच्यते। अत्र तावत् न्यायशब्दस्य एकं महावाक्यम् अर्थः। येन महावाक्येन अनिमितेः हेतुभूतः परामर्शो जायते, तत् महावाक्यं न्यायः इति उच्यते। यत् महावाक्यं मध्यस्थस्य संशयनिवृत्त्यर्थं प्रयुज्यते तत् महावाक्यं न्यायः इत्युच्यते। अयम् अत्र क्रमः। कश्चन पुरुषः शब्दः नित्यः इति वदति, अन्यश्च शब्दः अनित्यः इति वदति। तदानीं वादः प्रवर्तते। मध्यस्थस्य शब्दः अनित्यः, शब्दः नित्यः इति विरुद्धार्थ प्रतिपादक वाक्यद्वय रूप विप्रतिपत्तेः श्रवणेन संशयो जायते। तत्तत् वाक्यार्थबोधः प्रथमतः जायते, अनन्तरं तयोः वाक्यार्थबोधयोः परस्परं विरोधः ज्ञातः इति कृत्वा संशयो भवति। शब्दः नित्यो वा न वा इति। अयञ्च संशयः निवर्तनीयश्चेत् सः मध्यस्थः वादिनं प्रतिवादिनञ्च आह्वयति स्वस्वपक्ष समर्थनार्थम्। तत्र कः नित्यः, कुतः इत्यादयः प्रश्नाः मध्यस्थस्य क्रमेण अवतरन्ति। तस्य प्रश्नानां क्रमम् अनुसृत्य वादी वाक्यानि प्रयुङ्क्ते। नैयायिकमतरीत्या पञ्चवाक्यानि प्रयुङ्क्ते। तथैव प्रतिपक्षी अपि पञ्चवाक्यानि प्रयुङ्क्ते स्वपक्षसाधनार्थम्। तदनन्तरं मध्यस्थस्य युक्ति चिन्तनेन कश्चन निर्णयः भवति। तत्तद् वादिप्रयुक्तवाक्यैः मध्यस्थस्य कश्चन शब्दबोधो जायते। तेन परामर्शो जायते। परामर्शेन अनिमितिः जायते मध्यस्थस्य। एवं अनुमितिद्वयं जायते चेत् तदनन्तरं विमर्शः क्रियते, तस्य निर्णयः भविष्यति। अयमेव वादे क्रमः। तत्तत्पक्षस्य उपरि प्रतिपक्षिणा हेत्वाभासादयः दोषाः उत्थाप्यन्ते, तेन अपि विजयः कस्येति निर्णेतुं शक्यते। इतोपि स्पष्टतया
न्यायो नाम कः इति वदामः। परप्रतिपत्त्यर्थं यत् महावाक्यं प्रयुज्यते तत् महावाक्यं न्यायः। कश्चन पुरुषः पर्वतो वह्निमान् इति न जानाति, तं बोधयितुम् अन्येन कानिचन वाक्यानि प्रयुज्यन्ते, तानि वाक्यानि न्यायः इति उच्यते। उदाहरणं प्रथमतः पर्वतो वह्निमान् इति प्रयुङ्क्ते। इदं वाक्यं प्रतिज्ञावाक्यम् इति उच्यते। को वह्निमान् इति जिज्ञासाम् अनुसृत्य इदं वाक्यं प्रयुज्यते, पर्वतो वह्निमान् इति वाक्यं। तदनन्तरं कुतः इति प्रश्नः उदेति, तां जिज्ञासां प्रश्नवाक्येन उत्थितां धूमात् इति हेतुवाक्यप्रयोगेन अयं शमयति वादी। तदनन्तरं जिज्ञासा जायते, कथम् अस्य हेतोः गमकत्वम् इति। तदानीं यो यो धूमवान् सः वह्निमान् यथा महानसम् इति प्रयुङ्क्ते। तदनन्तरञ्च गमकं पक्षे वर्तते वा इति जिज्ञासा उदेति, तां जिज्ञासां शमयति, तथा च अयम् इति उपनयवाक्यम्। एतदनन्तरञ्च तादृशहेतुना पक्षे साध्यवत्वं निश्चीयते, उपसंह्रियते। केनचित् वाक्येन तद्वाक्यं निगमनम् इत्युच्यते। तस्य निगमनवाक्यस्य उत्थापिका जिज्ञासा, किम् अयं हेतुर्बाधितः इति। पक्षे साध्यं वर्तते इति निगमनेन बाधितत्वशङ्का गच्छति। एतानि पञ्चवाक्यानि अवयवाः इति कथ्यन्ते। पंचवाक्यात्मक समुदायस्य न्यायः इति नाम। एतानि एव वाक्यानि किमर्थं प्रयुज्यन्ते, अन्यान्यपि वाक्यानि प्रयोक्तुं शक्यन्ते किल इति प्रश्नः। कंटकोद्धारवाक्यम् इति एकम्, तद्वाक्यं प्रयोक्तव्यं वा न वा इति मणिकारः पृच्छति। प्रयोक्तव्यमिति निर्बन्धः नास्ति। पञ्चवाक्यप्रयोगानन्तरं नायं हेतुः दुष्टः इति वाक्यप्रयोगः भवति। इदं कंटकोद्धारवाक्यम् इत्युच्यते। इदं वाक्यम् अवश्यं प्रयोक्तव्यम् इति न निर्बन्धः। अस्तु, इमानि वाक्यानि प्रयुज्यन्ते इति ब्रूमः किल, मध्यस्थस्य संशयनिवृत्त्यर्थम् अथवा मध्यस्थस्य अनिमित्त्यर्थम्। इमानि वाक्यानि एव प्रयुज्यन्ते इत्यत्र नियामकं किम् इति कश्चन प्रश्नः। तत्र समाधानं हेतोः पञ्चरूपाणि भवन्ति। पक्षसत्वं, सपक्षसत्वं, विपक्ष असत्वं, अबाधितत्वं, असत्प्रतिपक्षितत्वम् इति हेतोः पञ्चरूपाणि भवन्ति। एतानि पञ्चरूपाणि
एतैः पञ्चभिः वाक्यैः साध्यन्ते। पश्यन्तु, हेतोः पक्षे वर्तमानत्वम् उपनयवाक्येन ज्ञायते, विपक्षे हेतोः असत्वम् उदाहरणवाक्येन व्यतिरेकव्याप्तिप्रदर्शकेन ज्ञायते। हेतोः सपक्षे सत्वं यत्र यत्र धूमः तत्र तत्र वह्निः इति उदाहरणवाक्येनैव ज्ञायते। हेतोः अबाधितत्वं हेतोः असत्प्रतिपक्षितत्वं च निगमनवाक्येन ज्ञायते इति तत्र रीतिः। अत्र वयं पश्यामः, एतानि पञ्चरूपाणि उदाहरण उपनय निगमनैरेव ज्ञायन्ते किल, तर्हि प्रतिज्ञा हेतोः प्रतिपादनं किमर्थम् इति अयं प्रश्नः अन्यैः दार्शनिकैः क्रियते। तत्र मीमांसकाः वदन्ति, पौनरुक्त्या असहाः वयम् इति कथयन्तः ते प्रतिज्ञावाक्येन पर्वतः वह्निमान् इत्यनेन अबाधितत्वम् असत्प्रतिपक्षितत्वं ज्ञायते। हेतुवाक्येन पक्षे हेतुसत्वं ज्ञायते, उदाहरणवाक्येन सपक्षसत्व विपक्षसत्वे ज्ञायेते, अथवा उदाहरणादित्रिकेण पञ्चरूपाणि ज्ञायन्ते इति उदाहरणपर्यन्तं यद्वोदाहरणादिकम् इति वयं त्रयवयवं ब्रूमः इति वदन्तः ते अवयवत्रयमेव स्वीकुर्वन्ति, अन्यथा पौनरुक्त्यं भवति इति तेषाम् आशयः। नैयायिकाः पञ्चावयववादिनः, तेषां निर्बन्धः वर्तते। वेदान्तिनस्तु पञ्चावयववाक्यानि प्रयुज्यन्ते, परन्तु तेषां निर्बन्धः नास्ति। व्यवहारे भट्टनयः इति वदन्तः अद्वैतिनः त्र्यवयववादिनः, विशिष्टाद्वैतिनस्तु तत्र निर्बन्धं न स्वीकुर्वन्ति। वादिनोः समयबन्धः कश्चन वर्तते। समयबन्धो नाम मध्यस्थस्य पुरस्तात् केचन नियमाः पूर्वं संकेतिताः भवन्ति, एतन्नियमानुसारेण अस्माभिः विचारः करिष्यते इति। तत्र यदि अवयवत्रयमेव प्रयोक्तव्यम् इति निर्बन्धः अस्ति चेत् तथा अवयवत्रयं प्रयुज्यताम्। अवयवपञ्चके निर्बन्धः अस्ति चेत् अवयवपञ्चकं प्रयुज्यताम्। कोऽपि निर्बन्धः नास्ति चेत् यथा ज्ञानप्राप्ति अवयवप्रयोगः क्रियताम् इति विशिष्टाद्वैतिनां प्रक्रिया। बौद्धास्तु एवमाहुः, अवयवद्वयमेव स्वीकर्तव्यम्, उदाहरणम् उपनयश्च। तर्हि निगमनं नास्ति चेत् पर्वते वह्निमत्वं कथं ज्ञायते, कथञ्च अबाधितत्वशङ्का अपैति इति प्रश्नः। तत्र समाधानं
तस्माद् वह्निमान् इति वाक्यम् अस्माभिः अध्याहर्तुं शक्यते। पक्षधर्मत्वं विपक्षासत्वं सपक्षसत्वं च इति ज्ञायते। तस्माद् वह्निमान् इति तु अध्याहर्तुं शक्यते इति बौद्धाशयः। मीमांसकाः वदन्ति नैयायिकमते पौनरुक्तदोषः भवति, बौद्धानां मते अध्याहारदोषः भवति। अतः त्र्यवयव सिद्धान्तः एव युक्तः इति। नैयायिकानाम् आशयस्तु पंचरूपाणि यैः वाक्यैः प्रतिपाद्यन्ते तान्येव वाक्यानि प्रयोक्तव्यानि इति न निर्बन्धः। जिज्ञासाक्रमेण वाक्यानां क्रमः न हि मध्यस्थः। पंचरूपाणि प्रतिपादयतु इति वादिनं वदति। मध्यस्थस्तु पर्वतो वह्निमान् इति भवता उक्तं तद् भवान् साधयतु इत्येव वदति। अतः जिज्ञासाक्रमेण वाक्यानां क्रमः भवेत् इति आशयः। को वह्निमान् कुतः कथमस्य गमकत्वम् इति रीत्यैव जिज्ञासा जायते, तत एव वाक्यानि प्रयोक्तव्यानि। अत्र किंचित् वक्तव्यम्। एवं जिज्ञासा मध्यस्थस्य वा सभ्यस्य वा अस्ति इति भवान् कथं जानाति? तथा सः स्वजिज्ञासाम् अवश्यं प्रकटयेद्वा इति चेत् समाधानं सः जिज्ञासां प्रकटयति न प्रकटयति वा संभावित जिज्ञासा क्रमः अस्माभिः आश्रियते। इयं जिज्ञासा सभ्येन मध्यस्थेन वा प्रकटीकर्तव्यैव इति न निर्बन्धः। इयं जिज्ञासा संभाव्यते इति नैयायिकानाम् उत्तरम्। अत्र प्रतिज्ञायां दोषाः भवन्ति, हेतुदोषाः भवन्ति, उदाहरण आभासाः भवन्ति। एते सर्वे हेत्वाभासेषु अंतर्भाव्यन्ते दार्शनिकैः। नैयायिकाः प्राचीनाः केचन दशावयववादिनः भवन्ति। जिज्ञासा, संशयः, शक्यप्राप्तिः, प्रयोजनं, संशयव्युदासः इति पञ्चापि अतिरिक्तान् अवयवान् ते कथयन्ति। न्यायभाष्ये अवयवसूत्रे एतेपि अवयवाः भवन्तु इति पृष्टं। दशावयवान् एके नैयायिका आचक्षते इति भाष्यम्। परन्तु एतेषाम् अवयवानां स्वीकारः नास्ति। एते च जिज्ञासादयः आत्मधर्माः न वाक्यरूपाः। यैः पदार्थैः वस्तुभिः मध्यस्थस्य परामर्शः भवितुमर्हति, तानेव वस्तुविशेषान् अवयवान् ब्रूमः। जिज्ञासादयः अन्यथा सिद्धाः भवन्ति इति आशयः। अतएव गंगेशोपाध्यायेन वाक्यत्वघटितलक्षणमेव सर्वेषाम् उक्तं वर्तते। एवञ्च वाक्यविशेषाः एव अवयवाः भवन्ति।
अत्र अन्योपि प्रश्नः भवितुमर्हति। प्रतिज्ञा इति प्रथमं वाक्यमेव मास्तु, साक्षात् धूमात् इति हेतुवाक्यमेव प्रयुज्यताम् इति। प्रष्टुः आशयः मध्यस्थस्य मया साधनीयं किमिति ज्ञापनीयं किल, तदर्थं साध्यनिर्देशः कर्तव्या, अयमेव साध्यनिर्देशः प्रतिज्ञा इत्युच्यते। मध्यस्थो हि किं वादिना साध्यते इति जानाति, यतः स एव किल विप्रतिपन्नः, वादिनं तदीयपक्षं साधयतु इति प्रेरयति। एवञ्च प्रतिज्ञा इति वाक्यं मास्तु, कुत्र किं साधनीयम् इति तु मध्यस्थः जानात्येव इति प्रश्नः। अत्र समाधानं, यद्यपि मध्यस्थः जानाति तथापि धूमादिति आरभ्यमाणे धूमेन साधनीयं किम् इति जिज्ञासा भवेत्। पर्वतो वन्यमान् इति वाक्यम् अव्यवहितपूर्वं यदि न प्रयुक्तं तर्हि धूमज्ञानज्ञाप्यः वह्निः इति न ज्ञायते। पूर्वम् अनेन वादिना प्रयुक्तं पर्वतो वन्यमान् इति वाक्यं पर्वतो न वन्यमान् इति वाद्यन्तरेण प्रयुक्तं यद् वाक्यं तेन व्यवहितं वर्तते। न केवलं तत्, तदनन्तरं मध्यस्थस्य पर्वतो वन्यमान् न वा इति जिज्ञासापि जाता। तदनन्तरं पर्वते वन्यमत्वं साधनीयमिति आकांक्षा मध्यस्थस्य जायते। तदनन्तरं को वन्यमान् इति सः जिज्ञासां प्रकटयति चेत् पर्वतो वन्यमान् इति वाक्यं तच्छामकं प्रयोक्तव्यमेव। पूर्वं प्रयुक्तं पर्वतो वन्यमान् इति वाक्यम् आवर्त्यते चेत् भवतु, आवर्त्यमानं तद्वाक्यमेव अस्माभिः प्रतिज्ञा इत्युच्यते। इतः परं प्रतिज्ञादीनां लक्षणानि कथ्यन्ते क्रमेण। सूत्रकारः साध्यनिर्देश प्रतिज्ञा इत्युक्तवान्। तस्य अभिप्रायः साध्यं नाम प्रज्ञापनीयं वह्न्यादिकं तेन विशिष्टस्य धर्मिणः यो निर्देशः भवति। निर्देशो नाम तद्विषयक ज्ञानजनक शब्द प्रयोगः। तथा च वह्नि विषयक ज्ञानजनक शब्द प्रयोगः अथवा वह्नि विषयक ज्ञानजनक शब्दः प्रतिज्ञा इति यदि उच्यते तदा वह्निः इति वाक्ये अतिव्याप्तिर्भवति। पर्वतो वन्यमान् इति वाक्यमेव प्रतिज्ञा भवति। वह्निः इति वाक्यं प्रतिज्ञा न भवति। तत्र अतिव्याप्ति स्यात्। एतद् वारणार्थं मणिकारेण अन्यत् लक्षणम् उच्यते। इदं द्रष्टव्यं, साध्यपदेन प्रज्ञापनीय
धर्मः यः वह्न्यादिः तद्विशिष्ट धर्मी विवक्षितश्चेत् वह्निः इति पदे कथम अतिव्याप्तिः भवति प्रतिज्ञालक्षणस्य। परन्तु मणिकारः साध्यपदस्य सूत्रस्थस्य प्रज्ञापनीयं वस्तु एव अर्थः इति कृत्वा अतिव्याप्तिम् उक्तवान्। मणिकारेण न्याय अवयवत्वे सति अनिमिति अन्यून अनतिरिक्त विषयक शाब्दबोध जनकं वाक्यं प्रतिज्ञा इत्युक्तम्। अयम् आशयः पर्वतो वह्निमान् इति वाक्यं न्यायावयवः अथ च अनिमिति अन्यून अनतिरिक्त विषयक शाब्दबोध जनक वाक्यं भवति। न्यायावयवत्वं नाम न्याय अंतर्गतत्वे सति प्रतिज्ञादि पंचक अन्यतमत्वम्। पर्वतो वह्निमान् इति पृथक् प्रयुक्ते वाक्ये अतिव्याप्ति वारणार्थं न्याय अवयवत्वम् इत्युक्तम्। यत्र तावत् न्याय अनन्तर्गततया पर्वतो वह्निमान् इति वाक्य प्रयोगः कृतः तत्र न्यायावयवत्वं नास्ति, तत् उदासीनवाक्यं। तत्र अतिव्याप्ति वारणार्थं न्यायावयवत्वम् इति दलस्य प्रवेशः। एवमेव अनिमिति अन्यून अनतिरिक्त विषयक शाब्दबोध जनक वाक्यत्वम् इत्यपि विशेषणम् अस्ति। अनिमिति शब्देन प्रकृतानिमिति स्वीक्रियते। पर्वतो वह्निमान् इति प्रकृतानिमितिः। तादृश प्रकृतानिमिति अन्यून अनतिरिक्त विषयक शाब्दबोधः अत्र अपेक्षितः। अनुमितेः यावान् विषयः तावान् विषयः यस्मिन् शाब्दबोधे भवति, अनुमितेः यः विषयः नास्ति तद् अविषयकः शाब्दबोधः कश्चन भवति। तादृश शाब्दबोधजनक वाक्यं प्रतिज्ञा भवति। नाम तस्य आशयः अनुमिति समान विषयकः एव शाब्दबोधः पर्वतो वह्निमान् इति प्रतिज्ञा वाक्येन जायते इति। एवञ्च प्रकृत न्याय अवयवत्वे सति प्रकृतानिमिति अन्यून अनतिरिक्त विषयक शाब्दबोधजनक वाक्यं अवयव विशेषः भवति प्रतिज्ञाख्यः। अस्मिन् प्रतिज्ञालक्षणे बहवो विचाराः कृताः भवन्ति। प्राधान्येन पर्वतो वह्निमान् इति वाक्यात् यः शाब्दबोधो जायते सः शाब्दबोधः वह्निमतः पर्वतस्य च अभेदं विषयीकरोति संबंधविधया।
पर्वतो वह्निमान् इति अनिमितिस्तु पर्वतस्य वह्नेश्च संयोगाख्यं संबंधं विषयीकरोति। एवंच वाक्यार्थबोधस्य अनुमितेश्च अन्यून अनतिरिक्त विषयकत्वं कथं भवति इति कश्चन प्रश्नः कुत्रचित् भवितुम् अर्हति। यथा अयं पचति इति प्रतिज्ञावाक्यम्, अयं पाककृतिमान् इति अनुमितिः भवति। तत्र अन्यून अनतिरिक्त विषयक शाब्दबोधजनकत्वं प्रतिज्ञावाक्यस्य भवति। कथमिति चेत् इदम् अनुमितिरूपं ज्ञानं विषयता संबंधेन अनुकूलत्व संबंधेन च पाक विशिष्ट कृति प्रकारक पुरुष विशेष्यक ज्ञानं भवति। अयं पचति इति वाक्यादपि तादृश एव बोधः भवति। आख्यातार्थस्य कृतेः समवायाख्य आश्रयता संबंधेन पुरुषे भानात् शाब्दबोधे। एवंच अनुमितेः शाब्दबोधस्य च अन्यून अनतिरिक्त विषयकत्वं तत्र भवति। एवमेव अयं गौः इति अनिमितौ यत्र गौः तादात्म्य संबंधेन साध्या भवति तत्रापि अभेद संबंधेन गो प्रकारक इदमर्थ विशेष्यक शाब्दबोधः तादृश एव अनुमिति रूपः ज्ञान विशेषः भवति इति तत्र अनुमित्यन्यून अनतिरिक्त विषयकत्वम् उपपादयितुं शक्यते। परन्तु पर्वतो वह्निमान् इत्यत्र तथा कर्तुं न शक्यते इति अस्य लक्षणस्य परिष्कारादिकं बहु विहितं वर्तते। प्रकृतानुमिति अन्यून अनतिरिक्त विषयक इति स्थाने पक्ष मुख्य विशेष्यक लिंगा विषयक इति वक्तव्यम् इत्यादि रीतिः अवलंबिता वर्तते। अत्र लिंगा विषयक इत्यस्य लिंगत्वा विषयक इति व्याख्यानं विधाय बहुपराक्रान्तं दीधितिकारेण रघुनाथ शिरोमणिना तद अनुयायिना गदाधर भट्टाचार्येण च अत्र सामान्यतः प्रतिज्ञालक्षणम् उक्तं, तस्य परिचयः कृतः। अनन्तरं हेतुवाक्यं वर्तते। हेतुवाक्यस्थले
एवं तत्र उपपादनं क्रियते। न्यायावयवत्वम् इति तु हेतुलक्षणेऽपि अस्ति। न्यायबहिर्भूत वाक्यवारणार्थं द्वितीयं दलं तु वर्तते साध्याविषयक शाब्दबोधजनक हेतु विभक्तिमच्छब्दत्वम् इति। तत्र साध्याविषयक शाब्दबोधे प्रकृतानमिति चरमकारण लिंगपरामर्श प्रयोजक शाब्दबोध जनक इत्यपि कश्चित् अंशः वर्तते। तत्र बहु नास्ति, विचारणीयम्। धूमादिति वाक्यम् अस्ति, तत्र हेतु विभक्तिः वर्तते। हेतु विभक्तिः पंचमी विभक्तिः। विभाषा गुणे अस्त्रियाम् इति सूत्रेण गुणहेतौ पंचमी विहिता। धूमः गुणहेतुर्भवति। अत्र गुणत्वं नाम चतुर्विंशति गुण अन्यतमत्वं न, अपितु स्वकार्यस्य ज्ञाप्यस्य वा आश्रये आश्रितत्वम्। जाड्येन जाड्याद्वा बद्धः इति उदाहरणम्। तत्र विकल्पेन तृतीया पंचम्यौ स्तः। जाड्येन जाड्याद्वा बद्धः। जाड्य कार्यं बन्धः। तदाश्रये पुरुषे वर्तमानत्वं जाड्यस्य वर्तते इति कृत्वा जाड्यं गुणहेतुः। धूमात् धूमेन वा वन्यमान् इत्यत्र धूमस्य ज्ञाप्यं भवति वह्निरूपं साध्यं। तदाश्रये पर्वते वर्तमानत्वं धूमस्य अस्ति इति कृत्वा धूमः ज्ञापकः। एवञ्च हेतु विभक्तिः पंचमी विभक्तिः। तादृश विभक्तिमच्छब्दः धूमात् इति वाक्यम्। तत्र साध्य अविषयकत्वं शाब्दबोधे विशेषणम्। साध्य अविषयक हेतु साध्य अविषयक शाब्दबोधजनक हेतु विभक्तिमच्छब्दः इत्युक्तम्। तेन किं भवति, हेतु विभक्तिः कुत्रचित् प्रतिज्ञावाक्येपि भवेत्। तादृश प्रतिज्ञायाः वारणं भवितुम् अर्हति। अत्र हेतु विभक्तिः इत्यत्र हेतुत्व प्रतिपादक विभक्तिः इत्यर्थः। हेतुत्वं नाम किम्? जनकत्वं ज्ञापकत्वं वा इत्यपि अस्माभिरुक्तम्। धूमादित्यादौ तु ज्ञापकत्वरूप हेतुत्वमेव उच्यते। पंचम्याः ज्ञापकत्वम् अर्थः। प्राचीनमते, नवीनमते ज्ञाप्यत्वम् अर्थः। ज्ञाप्यत्वं च जन्यज्ञान विषयत्वम्। धूमपदस्य धूमज्ञाने लक्षणम्। एवञ्च धूमज्ञानजन्य ज्ञान विषयत्वम् इति लभ्यते। इदञ्च विषयत्वं पर्वतो वह्निमान् इति पूर्वस्मिन् वाक्ये वर्तमानं यद् वह्निपदं तदर्थे अन्वेति। उभयं मिलित्वा धूमज्ञानजन्य ज्ञान विषयत्वाश्रय वह्निमद् अभिन्नः पर्वतः
इति शब्दबोधं जनयति। प्रतिज्ञायाः हेतुवाक्यस्य च एकवाक्यता स्वीकृता। अत्र कश्चित् प्रश्नः, पर्वतः वह्निमान् इति कथिते वह्निः कुतः इति प्रश्नः जायते, पर्वते वह्निमत्वं कुतः इति प्रश्नो न जायते। अतः पर्वतांशः शाब्दबोधे अनावश्यकः। एवञ्च प्रतिज्ञा हेतोः एकवाक्यत्वं नास्त्येव इति। तत्र समाधानं केवलं वह्नौ ज्ञापकाकांक्षा नास्ति, पर्वते वह्निमत्वं कुतः इत्येव ज्ञापकाकांक्षा वर्तते इति कृत्वा तत्र पर्वतपदार्थस्यापि वाक्यार्थबोधे अन्तर्भावः कर्तव्यः इति कृत्वा पर्वतो वह्निमान् धूमादिति वाक्ययोः एकवाक्यता अवश्यं स्वीकर्तव्या इति। पर्वते वह्निमत्वं कुतः इति जिज्ञासायाः धूमात् वह्निमत् महानसम् इति वाक्यार्थबोधेन निवृत्तिः न भवति। अतः पर्वतस्यापि शाब्दबोधे भानं स्वीकर्तव्यम्, एकवाक्यता स्वीकर्तव्यैव जिज्ञासानुरोधात्। तथैव उच्यते गदाधरभट्टाचार्यैः, एकधर्मि विशेषणतापन्ने अन्य विशेषक ज्ञानाधीन ज्ञान विषयत्व बोधगतायाः पंचम्याः अव्युत्पन्नत्वात् पर्वतरूप धर्मि विशेषणतापन्ने महानस विशेषक ज्ञान विशेषः यः भवति तदधीन ज्ञान विषयत्वं पंचम्या बोधयितुं न शक्यते इति। एवञ्च प्रतिज्ञा हेतोः एकवाक्यतापि अस्ति इति अस्माभिः प्रतिपादितं। प्राचीनास्तु पंचानापि वाक्यानाम् एकवाक्यता वर्तते, एकः महावाक्यार्थबोधः जायते इति वदन्ति। अयं महावाक्यार्थबोधः केवल निगमनार्थ विधेयकः अथवा उपनय एकवाक्यतापन्न निगमनवाक्यार्थ विधेयकः भवति इत्यादिकं ग्रन्थेषु द्रष्टव्यम्। दीधितिकारस्तु रघुनाथशिरोमणिः पंचानां वाक्यानां एकवाक्यतां न स्वीकरोति। तस्य अयम् अभिप्रायः प्रतिज्ञा हेतोरेव एकवाक्यता भवति। उदाहरणे तावत् उदाहरणान्तर्गतवाक्यानापि एकवाक्यता नास्ति। तत्र वाक्यार्थचतुष्टयं भवति। महानसं धूमवत् महानसं वह्निमत्, महानसान्यत् धूमवत् महानसान्यत् वह्निमत् इति वाक्यार्थचतुष्टयं भवति। अथवा वाक्यार्थद्वयं वा भवति। उदाहरणे एव एकवाक्यता नास्ति चेत् उदाहरणस्य वाक्यान्तरेण कथम् एकवाक्यता भवेत्? उपनयनिगमनयोः कथञ्चित् अननुषङ्गपक्षे एकवाक्यता भवेत्। पर्वतपदस्य निगमने अनुषङ्गः वर्तते इति पक्षे सापि एकवाक्यता न भवति। अननुषङ्गपक्षेपि एकवाक्यता न भवति इति आह
गदाधर भट्टाचार्यः द्रागेवतु पंचानाम अवयवानाम इति दीधिति ग्रंथः। तत्र प्रसंगात् अवयवानां कथम उपयोगः इति अपि उच्यते मया। अवयवानां श्रवणेन तत्तद् वाक्यार्थबोधः जायते। एतादृश वाक्यार्थबोधाः बहवः जायन्ते अथवा समूहालम्बनरूपः एकः वाक्यार्थबोधः जायते नाना मुख्यविशेष्यकः। एवं शाब्दबोधे जाते तदनन्तरं विशेषणतावच्छेदकप्रकारकज्ञानं जायते। नाम धूमः वह्नि व्याप्ति मान इत्याकारकं ज्ञानं जायते। तथैव धूमः पक्षधर्मत्वाश्रयः इत्यपि ज्ञानं जायते। तदनन्तरं विशिष्टवैशिष्ट्यावगाही ज्ञानरूपः परामर्शो जायते। अयमत्र क्रमः। वह्निव्याप्य धूमवान् पर्वत इति परामर्शः। अयञ्च परामर्शः शाब्दबोधात्मकः इति न। ततः पूर्वं वह्निव्याप्तिप्रकारक धूमविशेष्यकज्ञानं जायते विशेषणतावच्छेदकप्रकारकज्ञानं। विशिष्टवैशिष्ट्यज्ञानं प्रति विशेषणतावच्छेदकप्रकारकज्ञानं कारणमिति स्वीकारात्। धूमः पर्वतवृत्तिः इति ज्ञानमपि भवतु, परन्तु विशेषणतावच्छेदकं प्रकृते वह्निव्याप्यत्वमेव। एतादृश विशेषणतावच्छेदकप्रकारकज्ञानं प्रति समूहालम्बनात्मकः न्यायजन्यबोधः कारणम्। उपनयवाक्यात् वह्निव्याप्याभिन्न धूमवदभिन्न पर्वतः इत्येव ज्ञानं जायते इति कृत्वा उपनयवाक्यार्थबोधस्य परामर्शस्य च एकरूपता नास्ति। अतः न पौनरुक्त्यम् इति आशयः नवीनानाम्। इतः परम् उदाहरणं पश्यामः संक्षेपेण। व्याप्ति प्रतिपादकं वाक्यम् उदाहरणं यो यो धूमवान् स वह्निमान्। अत्र वीप्सया व्याप्तिः लभ्यते। सर्वत्रैव धूमवत्सु अधिकरणेषु वह्निमत्वम् अस्ति इति अत्र प्रतिपाद्यते। अत्र उदाहरणविषये किञ्चित् वक्तव्यम्। सः सः इति द्विरुक्तिः अनावश्यकी। यो यो धूमवान् सः वह्निमान् इत्युक्तावेव व्यापकत्वस्य लब्धत्वात्। विवर्णभावं ससभूमिपालः इति महाकविप्रयोगः कथं सङ्गच्छते इति चेत् सङ्गच्छते न्यायप्रयोगकाले एव द्विवारं तच्छब्दप्रयोगः न कर्तव्यः। मालती माधवेपि तथा एकवारमेव तच्छब्दप्रयोगः दृश्यते।
व्याप्ति द्विविधा अन्वय व्याप्ति व्यतिरेक व्याप्तिश्च यो यो धूमवान् स वन्यमान् यथा महानसम् इत्युक्ते अन्वय व्याप्ति प्रतिपादकम् उदाहरणम्। यो न वह्निमान् सः न धूमवान् यथा ह्रदः इत्युक्ते व्यतिरेक उदाहरणं भवति। इतः परम् उपनयः अस्तु हेतोः व्याप्तिमत्वं व्याप्तिमान् सः हेतुः पक्षे वर्तते वा इति संशये सति उपनयः प्रवर्तते। उपनयेन पक्षवृत्तित्वमात्रं हेतोर्बोध्यते इति प्राचीनाः, सिद्धान्तिनस्तु नैयायिकाः नवीनाः व्याप्तिविशिष्टपक्षधर्मत्वम् उपनयेन बोध्यते इति तेषाम् आशयः। अनन्तरं भवति निगमनं। निगमनं तस्मात् तथा इत्याकारकं वाक्यं। व्याप्ति विशिष्ट पक्षधर्मता वता धूमेन पर्वते वह्निमत्वस्य निगमनं क्रियते। अयम् आशयः। एतादृश व्याप्ति पक्षधर्मताभ्याम् अथवा व्याप्ति पक्षधर्मता ज्ञान रूपेण परामर्शेन पर्वते वह्निमत्वं यदि सिद्ध्यति तदानीं पर्वतः वन्यभाववान् इति बाध निश्चयो वा पर्वतः वन्यभाववान् न वा इति बाध संशयो वा नोदेति। बाधव्याप्यः सत्प्रतिपक्षोऽपि न भवति। अन्यथा बाधस्य प्रसक्तिः स्यात्। एवञ्च तस्मात् तथा इति निगमनं व्याप्तिविशिष्ट पक्षधर्मता वत् हेतोः पक्षसाध्यवान् इति प्रतिपादयति। अयञ्च न्यायावयव प्रकारः विशेषरूपेण न्यायभाष्ये प्रतिपादितः। अस्माभिः अत्र स्थालीपुलाकन्यायेन किञ्चिदेव प्रदर्शितं वर्तते। वयं श्वः पश्यामः पुनः। नमस्कारः।